शंभो शंकर अंतरपुष्प ओम सद्यः ध्यातं हृदयां ध्यायाय नमो नमः भवे भवे नाद भवे भवाय नमः वामदेव नमः जयेश्वराय नमः जयेश्वररुद्राय नमः काराय नमः कलवलिने नमः वटनां परब्रह्म सर्वभूतनां परमात्माय नमः अघोरेभ्यः घोरकृतः सर्वेभ्यः सर्वद्रवेभ्यः नमस्ते सर्वद्रवेभ्यः पूज्येभ्यो प्रदक्षिणं यानगानं भवनजन्मः कृतनजः दारिद्र्यमुक्षणदुर्दे पापं पालात्त पापदं बहत्रामः कृपया देवसमः अगतोत्सरान्निधा सर्वन्नास्तित्व रक्ष रक्ष महेश्वर रक्षण महेश्वर आत्मविशुद्धकारांतर्गमे शिरसं नमस्कारं చేస్తూ చెప్పండి మమ గంగా గంగా పార్వతి పార్వతి సమేత రామలింగేశ్వర స్వామిని